यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशितुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रोक्षैः नादैः समुद्वेजितः सर्वलोकः भवद्विलोकावधिगोपवाटीं प्रमर्द्य पापः पुनरापतत्वाम् तार्क्ष्यार्पिताङ्घ्रे स्तवतार्क्ष्य एषः चिक्षेपवक्षो भुवि नामपादं भृगोपदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य खुराञ्चलं द्रागमुञ्च चिक्षेपितदूरदूरं सम्मूर्छितोऽपि द्युतिमूर्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां त्वं वाहदण्डे कृतधीश्च बाहदण्डं यथास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः सप्ति भवन्नप्ययमैक्यमागात् आलम्भमात्रेण पशोः सुराणां प्रासादकेनोत्न इवाश्वमेधे कृते त्वया हर्षवशाः सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयं कंसाय ते शौरिसुतत्वमुक्त्वा तं तद्वधोक्तं प्रतिरुध्यवाच प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभीष्टुतो भोः कदापि गोपैः सह काननान्ते नीलायनक्रीडनलोलुपं त्वां मयात्मजप्रापदुरन्तमायो व्योमाभिधो व्योमचरोपरोधि सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशुंश्च गुहासु कृत्वापि दधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितो भूत् एवं विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्च्छामतुलां व्रजस्य पदे पदे नूतनयन्न सीमं परात्मरूपिन् पवनेशपायाः। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।